हरे माया ब्रह्मान् ब्रह्मणं ब्रह्मवर्चसि जयतमराष्टे राजन्यासु पुरायि कवयोतिव्यादिमहरथोज्जयतां दोघ्रीधेनुर्वोढ नडबानासो सब्देः पुरन्दिर्योखाजिष्णु रथेष्ठाः सभेयो जुवस्य जजमानस्य वीरो जायतां निकामे निकामेन पर्जन्यो बर्हतु फलवतयो नवोपकदय पचयन्तां योगक्षेमो नः कल्पतम्। मैं डॉक्टर धर्मेंद्र तिवारी, सहायक प्रोफेसर, वेद विभाग, जूथालाल संस्कृत महाविद्यालय मझौलिया, पश्चिमी चंपारण। मैं आज वेद विषयक याज्ञवल्क्य शिक्षा के व्याख्या के श्लोकों के व्याख्या भाग पर विचार विमर्श करने जा रहे हैं। जी कैसे इसका व्याख्या होगा, अन्वय व्याख्या के बारे में हम लोग विचार विमर्श करेंगे। उदातानुदाते तु वामाया भ्रुवम आरभेत उदातस्वरितोदातः क्रमात् दक्षिणतोऽभ्यसेत्। उदातादात अनुदाते तु वामायः भ्रुवः आरभेत उदातस्वरितोदातः कर्मात् दक्षिणतः न्यसेत्। उदातादीनां हस्त प्रदर्शने वाम दक्षिण विन्यास प्रकारमाह। उदाताद उच्च स्वर युक्तात् उच्चैरुदातः अनुदाते नीचस्वरे परतः स्थिते सति तु पुनः उदातस्योच्चारणे हस्त संचालनम वामाया वाम भागी स्थिताया भ्रुवः आरभेत। वाम भागे करो धारणीय अत्रोदाहरणम यथा ततो विराट जायेति मंत्रस्योत्तरार्धभागे स जातो अत्यरिच्यत इत्यस्मिन् स्थाने सकारोत्तरवर्तिनो कारस्योदात्तस्योच्चारण काले हस्तस्य वामभागे स्थितिः न तो दक्षिण पूर्व प्रान्ते तस्योदातस्य स्थितिर्विधेया उत्तरत्रं जकारोत्तरवर्तिन अकारस्य अनुदातस्वरूपस्य भावात् इत्थमुदाते वामतः हस्तविन्यासं प्रतिपद्यानुदाते दक्षिणभागात् हस्तविन्यासं व्यज्यते। अनुदाते दक्षिणतो हस्तविन्यासं कुर्यात् इत्यनुसारेण उदातो स्वरितोदातः तथा विधेन यस्यानुदातस्याग्रे उदाता स्वरितः उदातश्च क्रमशः आनुपूर्वेण स्युः। एवं भूते तस्मिन् अनुदाते हस्तं दक्षिणतो न्यसेत् क्षेपं कुर्यात्। अत्रोदाहरणं यथा ईखेत्वा इत्यनयोः पदयोः ऊर्जे इति पदेन सा संहिता विवक्षायाम् अनुदाते काले दक्षिणतो हस्तो न्यस्तव्यः। अत्रायं निष्कर्षः यत्रानुदाते अनुदातपरकोदातपरत्वं स्यात् तत्र पूर्वानुदाते हस्तस्य दक्षिणतो न्यासः यत्रानुदाते स्वरित परकोदातपरत्वं स्यात् तत्रानुदाते धः हृदि हस्तस्य न्यासः। स्वरितोदातः क्रमादिति वचनेन स्वरितस्य अनुदाति भूतस्यैव ग्रहणम् अन्यथा स्वरितोदाता अत्रोदात ग्रहणं व्यर्थं स्यादिति। उदातादुच्चतरं नास्ति नीचा नीचतरं यथा तथा अक्षरातुल्ययोगाच्च नीचे निजगतानि च। तुल्ययोगात् अक्षराच्च नीचे निजगतानि भवन्ति। अत्र कारणं माह उच्चात् उच्चतरं स्वरं किंचित् नास्ति तथा नीचात् नीचतरं किमपि नास्ति। तुल्ययोगात् अक्षरात् समानयोगात् वर्णात् अनुदातादित्यर्थः च पुनः नीचे
अनुदाते परे नीचगतानि निम्नगतिकानि अनुदातानुगतानि उदातमयानि इति यावत् अत्रायमाशयः अन्तिमनुदातं प्रतीक्षमाणः पूर्वेनानुदातः स्वेन मध्ये एव प्रदर्श्यमाणाः तिष्ठन्ति प्रचयवत् इति। अत्र कारणं महा उच्चात् उदातात् उच्चैरुदातः उच्चतरं महतरमेतन्नामकं भिन्नं स्वरं किमपि नास्ति तथा तेनैव प्रकारेण नीचात् अनुदातात् नीचैरनुदातः नीचतरं तदाख्यमन्यते स्वरं किमपि न विद्यते। अस्मात् कारणात् चरमनुदातं यावद् पूर्वस्थेष्वनुदातेषु उच्चार्यमाणेषु मध्ये एव हस्तः प्रचयवत् प्रदर्शनीयः। यथा गायत्री इत्यस्मिन् स्थाने गकारोत्तरवर्ती अकारो हस्तेन प्रदर्श्यमाणो मध्ये एव तिष्ठति, यकारोत्तरवर्ती अकारो दक्षिणे न्यस्यते। स्वरितादनुदाता जे प्रचयांस्तान प्रचक्षते एकस्वरानपि च तानाहुस्तत्त्वार्थचिन्तकः तत्त्वार्थचिन्तका स्वरितात् अग्रे जे अनुदाता तान प्रचयान प्रचक्षते अपि च तान एकस्वरान आहु। तत्त्वार्थचिन्तका तत्त्वस्य सारभूतस्य अर्थस्य पदार्थस्य जे चिन्तकाः चिन्तनशीला आचार्या मनुष्यः विद्वांसः स्वरितात् वर्णात् जे अनुदातास्तान प्रचयान प्रचक्षते वदन्ति एवं च तान स्वरितादुत्तरे पठितान अनुदातान आहु कथयन्ति। उदाहरणाञ्चात्र गणानन्त्वा इत्यस्मिन् स्थाने स्वरितात् परस्य त्वेत्यनुदातस्य परिचयत्वं भवति तथा च परातिशाख्ये शुक्लयजुर्वेदीये स्वरितात् परम् अनुदातमुदात्तमयम् अनेकमपि नोदात स्वरितोदयम् उदात्तमयमित्यत्र प्राचुर्ये मयट प्रत्ययः तेन कारणेन अनुदाते बाहुल्येन उदातत्वस्य विधानात् किञ्चिदनुदातत्वमपि विशिष्यते। अस्मात् कारणादेव स्वरितवत् प्रचयेपि हस्तप्रदर्शने प्रचयं नासिकाग्रतः इति याज्ञवल्क्यशिक्षायां कर्णशूले च स्वरितः इति च मध्ये नासिकाग्रे स्थितिरुक्ता संगच्छते। प्रचयो यत्र दृश्येत ततहन्यात् स्वरं बुधः सरितः केवलो यत्र मृदुं तत्र निपातयेत् मुष्ठाकृतिर्मकारे स्यान्नकारे तु नखग्रह। यत्र प्रचयो दृश्येत तत्र बुधः स्वरः स्यात् यत्र केवलः स्वरितः तत्र मृदुं निपातयेत् मकारे मुष्ट्याकृतिः स्यात् नकारे तो नखग्रह। स्वरितात् परः प्रचयः यत्र अस्मिन् स्थाने दृश्यते अवलोकयेत् तत्र तस्मिन् स्थाने बुधः वैदिको विद्वान् स्वरं स्वरित स्वरं हन्यात् हननं कुर्यात् अर्थात् वेगेन पातयेत् आननात् कारात् चैव। अत्रोदाहरणं यथा गणानन्त्वा इत्यत्र नकारोत्तरवर्तिनः आकारस्य स्वरितस्य शीघ्रेण निपातः ततः परसत्वेति प्रचयास्तित्वात् यत्र यस्मिन् स्थाने च केवलः प्रचय परत्वविरहितः स्वरितः स्वरितवर्णः तत्र तस्मिन् स्थाने स्वरितं स्वरं मृदुं मृदुत्वभावेन यथा भवेत् तथा मुखात् कराच्च निपातयेत् निपातं कुर्यात् मध्ये आनेदित्यर्थः। यथा पुरुषं पादोऽस्येत्यत्र रेफोत्तरस्कारस्य स्वरितस्य मृदुत्वं पातः। साम्प्रतं हस्तावयेन प्रदर्शनस्थलानि कथ्यन्ते प्रत्यवसानगतेर्धमातृके मकारे हस्तस्य करस्य मुष्ठ्याकृतिः मुष्ठीवदाकृतिः स्याद् भवेत् यथा गणानन्त्वा धम् इत्यादौ। नकारे तु अवसानगते नकारे नखग्रह मने तर्जन्या नखग्रह तर्जन्या नखस्यांगुष्ठेन स्पर्शो विधेय यथा सहस्तो
शमीन इत्यादि स्थलेषु। ककारान्ते टकारान्ते ङणे तर्जनिकां नमेत् पंचांगुल्यम पकारे च तकारे कुंडलाकृतिः। हस्तावयेन कुत्र केन रूपेण नमनम ऊर्जादित्याचार्यः ककारान्ते ककारस्य क ख ग घ अन्ते ककारान्ते टकारान्ते ट ठ ड ढ अन्ते एवं ङणे ङकार ड़कार विशिष्टे अवसानगतस्वरे। ङण इत्यत्र द्वंद्वात्मका समाहारः तर्जनिकां तर्जनीमांगुलिम आंगुष्ठ समीपस्थांगुलिम नमेत रेप सदृश वर्णेन दर्शयेदित्यर्थः। च पुनः पकारे पवर्गे पकार विशिष्टे अवसानगतस्वरे पंचांगुल्यम आंगुष्ठमारभ्य कनीनिका पर्यन्तं कुर्यात् पंचांगुली नामेकस्मिन् स्थाने संकोचम कुर्यात्। च पुनः तकारे तवर्गे अवसानगते स्वरे कुंडलाकृति कुंडलवद आकृति अत्र माशयः प्राभिप्रायः अंगुष्ठेन तर्जनमुप संसर्ग स्वरूपा प्रदर्शनीया। अत्र क्रमेणोदाहरणानि यथा ककारे अद्यवोच ढक् टकारे संस्रवः वाट् एवं च ङणयोस्तुदाहरणे पदपाठतो ज्ञेये तथा च ङकारे दध्यं ढकारे बृखण वसु पकारे गायत्री त्रिष्टुप तकारे च यथा सहस्र पात इत्यादि दाविति। ऊर्ध छेपाच जोष्मा स्यादधः छेपाच जा भवेत् एकैका मुत्सृजे धीरः स्वरिते तु भयं क्षिपेत्। ऊर्ध्व छेपात जा उष्मा स्यात् च अधः छेपात या उष्मा भवेत् धीरः एकाम उत्सृजेत स्वरिते च उभयं क्षिपेत्। ऊर्ध्व छेपात ऊर्ध्वम उपरि भागे छेपः निक्षेपः जत्र तस्मादुदात्तात् राजा चर्चिता उष्मा विसर्गः। च पुनः अर्धक्षेपात् नीचै छेपो निक्षेपो जत्र तस्मादनुदातात् प्रस्याद्वा ज उष्मा विसर्गो भवेत् तदा तस्मिन् काले तस्याः समुच्चारण काले धीरः प्राज्ञो विद्वान् स्वस्थचितः एकैकाम् एकाम् कृत्वा क्रमशः तर्जनीं कनिष्ठिकाञ्च अंगुलिम् उत्सृजेत् स्वसमूहात् बर्हिनि सारयेत्। अत्रायं निष्कर्षः उदात्तात् परस्मिन्नु स्मरणे दृष्टे सर्वासाङ्गुलीनां संकोचं कृत्वा तर्जनीमेकां स्वयूथाद् बर्हिनि सारयेत्। तर्जन्या प्रथमोपस्थितत्वात् उदाहरणञ्च अत्र ततो विराट जायत पुरम् अधः छेपात् युक्त्वा स्वरितेऽपि कनिष्ठकाक्षेपे प्राप्त अपवाद स्वरूपं माह स्वरिते स्वरितात् परे विसर्गे दृष्टे तु पुनश्च उभयं तर्जनी कनिष्ठिके इति द्वयं क्षिपेत् वत्स शृंगवत् परित्यजेत्। अंगुष्ठाकुंचनं लघ्वावनुसारे त्वपागुं रसम दीर्घे रंगे च तर्जन्या प्रसारः परिकीर्तितः। अपागुं रसम लघौ अनुस्वारे अंगुष्ठ आकुंचनम दीर्घे रंगे च तर्जन्या प्रसारः परिकीर्तितः। अपागुं रसम इति यजुर्वेदीय मंत्रे लघौ अनुस्वारे कथयमान लक्षणे गुंकारे अंगुष्ठाकुंचनम अंगुष्ठस्य मुखंज्ञांगुलेः आकुंचनम मन तर्जनीं पृष्ठे कार्यमिति अत्र लाघवाविति पदे गुरोः अपि उपलक्षणं भवति तथा चोक्तं दीर्घे तु देशनीत्याज्या क्षिप्रं स्यात् द्विलके लघौ आनुषंगिक क्षिप्रलक्षणं च यथा शिक्षाग्रन्थे तर्जन्या पृष्ठसंश्लिष्टं मंगुलं चाग्रनामितं तं वै क्षिप्रं विजानीयात् स्वर विभिरुदीरितम्। अनेन संयोगाद्य अनुस्वारे कथ्यमान लक्षणोपेते गुरौ लघौ च तर्जनंगुल्ये पृष्ठे अंगुष्ठाग्र प्रकर्षेण क्षेपः सिद्धः
दीर्घे अनुस्वारे कथ्यमान लक्षणे ठकारे यत्रोदाहरणं यथा गणपति गुं हवामहे इति रंगे अर्धानुसारे कथ्यमान लक्षणे सार्धद्वयंकयुक्ते सार्धैकांकयुक्ते च द्विविधेपि यथा लोकांग अकल्पयन इति जहि शत्रुं रप इति च चकारादुदादात् परस्मिन्नुस्मृति यथा सहस्राक्षः इत्यत्र विसर्गे तर्जन्यः अंगुल्यः प्रसार प्रकृतिता तथा चोक्तम मल्ल सर्व शिक्षायां स्वरितेभ्यः क्रमेण इव दक्षिणोत्तरगामिनी कनिष्ठिका तर्जनी चैव त्याजा तुर्वे हि देशिनी अनुदातयुते हरस्वे सस्वराच्च परेपि वै सुज्ञै कनिष्ठिका त्याजा सविसर्गे द्विजोत्तमैः एतेनाद छेपादुष्मणि कनिष्ठिकामोचनम पूर्वस्मिन् पद्ये फलितम् तर्जंगुष्ठयो स्पर्श उदातं प्रतिपद्यते नीचन्तु मध्यमां कुर्याच्छेषं नीचतरं क्रमात् उदातं प्रति तर्जनी अंगुष्ठयोः स्पर्श पद्यते नीचं तु मध्यमां कुर्यात् शेषं स्वरितं क्रमात् नीचतरम् अस्यां जाजुषी शिक्षायामपि सामवेदीय स्वर प्रदर्शनार्थं करसञ्चालनस्य आचार्याः निर्देशं कुर्वन्ति तद्यथा सामवेदे खड्जादय ये सप्त स्वरा प्रथिताः सन्ति ते एव तैत्तरीय प्रातिशाख्ये भिन्नामपि प्रसिद्धा भवन्ति येषां नामानि च सन्ति कृष्टा प्रथम द्वितीय तृतीय चतुर्थं मन्त्रः अतिस्वार्जः एतेषां स्वराणामुदातादि स्वान्तर्भाव पूर्वमेव स्वरप्रकरणे पुरोक्तस्तत्र उदातं प्रति निषादगन्धारयोः स्वरयोः तर्जनङ्गुष्ठयोः एतन्नामकाङ्गुष्ठयोः स्पर्शः पद्यते विद्युते करणीयः नीचम् अनुदातं प्रति तु निश्चयेन ऋखवदैवतयोः स्वरयोः मध्यमां मध्ये स्थिताङ्गुलिम् अङ्गुष्ठस्पृष्टां कुर्याद्विदधित शेषम उदातानुदात भिन्नं स्वरितं खड्जं मध्यमं च क्रमात् क्रमशः कुर्यात् समाचरेत् अत्रायं भाव अनामिकां कनिष्ठिकां कनिष्ठिकामूलं च स्पर्श कुर्यादिति नारदीय शिक्षायान्तस्य विस्तरेण चर्चा विद्यते तद्यथा अंगुष्ठयोस्तमे कृष्टो ह्यंगुष्ठे प्रथमः स्वरः परदेशिन्यां तु गंधार ऋखवस्तदन्तरम् अनामिकायागुं खड्जस्तु कनिष्ठिकायां च दैवता तस्याधस्ताच्च जोन्यास्तु निषादं तत्र विन्यसेत् प्रसंग प्राप्त परिचयोपेशां तद्यथा जः सामगानं प्रथमः सवेणोर्मध्यमः स्वरः जो द्वितीय स गान्धारस्तृतीयस्तृखवः स्मृता चतुर्थ खड्जः इत्याहुः पंचमो दैवतो भवेत् षष्ठो निषादो विज्ञेयः सप्तमः पंचमः स्मृता इत्यन्यस्य एव प्रकारः स च शाखाभेदेन आर्चिकादिभेदेन च व्यवहर्तव्यः स्वरितं यद् भवेत् किंचित् सवकारोस्मकं ततः ह्रस्वं वा यदि वा दीर्घं निक्षेप उभयोरपि यद् किंचित् समवकारोस्मकं ह्रस्वं यदि वा दीर्घं स्वरितं भवेत् तथा उभयो अपि निक्षेपः याज्ञवल्क्य शिक्षायां स्वर प्रकरणे यदुक्तं स्वरिते तूभयं क्षिपेदि तेन सर्वत्र उभयक्षेपे प्राप्ते अत्र विशेषेण नियमनां यथा स्वरितं यदीति यत् किंचित् सर्वमपि समवयकारोस्मकं वकार विसर्गाभ्यां सहितं ह्रस्वं ह्रस्वसरितं वा अथवा दीर्घं स्वरितं स्वरितत्वयुक्तं वर्णमनुदात पूर्वं भवेत् स्यात् ततः तस्मात् वर्णात् मन परे विसर्गे दृष्टि उभयोरपि तर्जनी कनिष्ठकयोः अंगुल्योः एव निक्षेपः बहिस्त्यागः कार्यकरणीय इति यावत् अत्र क्रमेण ह्रस्व दीर्घ योः उदाहरणे यथा देवो वः सविता इति ह्रस्वस्य अतिविश्वाः परावतः इति दीर्घस्य च। तो आज हम लोग याज्ञवल्क्य की शिक्षा के स्वर के बारे में
उसके स्वर के श्लोकों के व्याख्या के बारे में हम लोग विचार विमर्श किए। फिर चौथे भाग को अगले दिन हम लोग विचार विमर्श करेंगे। तब तक के लिए मैं अपनी वाणी को विराम देता हूँ। जय हिंद, जय भारत, धन्यवाद।